देवता वासो देवता सूर्यो देवता चंद्रमा देवता वशवो देवता रुद्रा देवता दित्या देवता मरुतो देवता विश्वे देवा देवता बृहस्पति देवतेन्द्रो देवता वरुणो देवता। ओम कर्पूर्वे साध्याः शान्तिदेवाः। ओम एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात्। ओम कात्यायने च विद्महे कन्याकुमारिकाय धीमहि तन्नो देवी प्रचोदयात्। ओम तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रा प्रचोदयात्। भवानि च पुष्पाञ्जलि मया दत्तां गृहाणां परमेश्वर। मंत्र पुष्पांजलिं समर्पयामि। यानि कानि च पापानि जन्मान्तरकृतानि जातानि सर्वाणि नश्यन्तु प्रदक्षिणायां पदे पदे प्रार्थना पूर्वकं नमस्करोमि। ओम सौराष्ट्रे सोमनाथं च श्रीशैले मल्लिकार्जुनम् उज्जैन्यां महाकाल ओंकाराममलेश्वरम् पराल्यं वैद्यनाथं च डाकिन्यां भीमशङ्करम् सेतुवन्दे तु रामेशं नागेशं दारुकावणे वाराणस्यं च विश्वेशं त्र्यम्बकं गौतमीतटे हिमालये तु केदारं घुस्मेशं च शिवालया एतानि ज्योतिर्लिङ्गानि सायं प्रातः पठेन्नरा सप्तजन्म कृतं पापं विस्मरणेन विनश्यति सर्वाबाधा विनिर्मुक्तो धनधान्यासुतान्विता मनुष्य।